ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ अथ षट्विंशतितमं दशकं काचेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः घण्टातिराजः त्वद्भक्तात्मा च चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कम्भोद्भूतिः सम्भृतः क्रोधभारः स्तब्धात्मा त्वं अस्ति भूयं भजेति शप्त्वाद्धैनं प्रत्यगात् सोऽपि लेभे अस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोधे बोधेर्मध्ये त्रिकूटे क्रीडन् शैले यूथपोयौ वाशाभिः सर्वान् वर्षिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभग स्वेन स्थाम्ना दिव्यदेहत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते सरस्यां यूथैः साधून् त्वत्प्रणुन्नोभिरेमे हुस्तावद्देवलस्यापि शेपत् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वगानां त्वत्सेवाया वैभवा दुर्निरोधं युध्यन्तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्य सिद्ध्यै नक्राक्रान्तं हस्तिवर्यौ व्यधास्त्वम् अर्तिव्यक्त प्रातनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्य प्रयाते सर्वात्मा त्वं भूरिकारुण्यवेगात् ताक्ष्यारूढः प्रेक्षितो भूः प्रपुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेणत्वन्नक्रवर्यौ व्यधारीः गन्धर्वेऽस्मिन् मुकुटशेपे स अस्ति त्वत्सारूप्यं प्राप्य दीप्यते स्म वृत्तं त्वाञ्च माञ्च प्रगेयः
गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं कतस्त्वं धिष्ण्यो विष्णु पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षट्विंशतितमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते, नारायणाखिलगुरु भगवन्नमस्ते। सप्तविंशतितमं दशकं श्रीराप्तिमथने कूर्मावतारवर्णनम्। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं देवदांसजानाम् शापेन प्रथितजरेऽथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु सर्वात्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्मात्यैः स्तुतमहिमाचिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना ये दितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वं सन्धानं कृतवति दानवैसुरौघ्ये मन्थानन्नयति मदेन मन्तराद्रुम् पृष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सत्यस्त्वौ विनिहितवान् वयः पयोधौ आधाय द्रुतमथ वासुकिवरत्रां पाथोद्धौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् शब्दाद्रौ शुभितजलोदरे तदानीं दुग्धाब्धौ भारतो निमग्ने देवेषु व्यथितमेषु तत्प्रियैषी प्राणैषीः कमठतनु कठोरपृष्ठां वज्रादिस्थिरतरकर्परेण विष्णु विस्तारात् परिगतलक्षयोजनेन अम्भोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यत् त्वितय गणेऽपि सर्पराजी वैवश्यं परिशमयन्नविवृधस्तान् उद्दाम भ्रमणगिरीन्द्रङ्गस्तैकस्थिरतर हस्तपङ्कजन्त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदाद् उद्भ्रान्तानुनुवुर्पातपुष्पवर्षाः तैत्यौघे भुजगमुखानिलेन तप्ते तेनैव
इव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्या तव किल देववारिवाहाः प्रावर्षन्नमृषन्नमरगणान् दैत्यसङ्घाम् उद्भ्राम्य बहुतिमि नक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वङ्करयुगहृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते, नारायणाखिलगुरु भगवन्नमस्ते। अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलं तरलानलं पुरस्ताद् जलधेरुदिवि जगालकालकूटम् अमरस्तु दिवादमोदनिघ्नः गिरिशस्तन्निबपौ भवत्प्रियार्थं विमतस्तु सुरासुरेषु जाताः सुरभिस्तामृषुष्ण्यधास्त्रिधामन् हयरत्नमभूतधेभरत्नं चापसरसुरेषु तानि जगदीश भवत्पराददानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तकृते तदैव देव्यैः त्रिदशेन्द्रो मणिपीठिका व्यदारीत् सकलो बहुकृताभिषेचनीयैः ऋषयस्तां श्रुतिभिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धः त्वदपाङ्गैरवविभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारा ताममराद्योन्वभूषन् वर्णस्रजमातभृङ्गनादां तदहति सा कुचकुम्भमन्दकयान पदसिञ्जितमञ्जुनूपुरा त्वां कलितौ व्रीलविलासमाससाद गिरिशद्रुहिणा सर्वदेवां गिरिशद्रुहिणा द्रुहिणादि सर्वदेवा गुणभाजोऽप्यविमुक्तदोषलाशाम् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानि थैनां भुवनानां जननी मनन्यभावां
त्वदुरो विलसत्त दीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमातदानी मदयन्ती खलवारुणी निरागत तमसः पदवी मदास्त्वमेनाम् अधिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोम्बुरि राशिः अमृतं कलशे वहन्कराभ्याम् अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटात्युत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति 28तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। 29तमं एकोनत्रिंशतमं दशकं देवानाममृतोपलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरस्सु दैत्येषु तान् शरणाननुनीय देवान् सत्यस्तिरोदधितदेव भवत्प्रभावादुद्यत्स्वयूथ्य कलहादितिजा बभूवुः श्यामां रुचापि वयसापि ददानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरा प्रान्त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः तृष्णाकुलाः प्रतीययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविव शानभिया च तोमून् विश्वस्यते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहस्त्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेव दैत्या लीलाविलासगतिभिः समतासुधान्ताम् अस्मास्वीयं प्रणयि नीत्यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वद्भानुमद्धपरिपीत सुधौ व्यलावीः त्वत्तत्सुधाहरणयोग्यफलं वरेषु तत्त्वागते त्वयि सुरैः खलु देव्य गृह्णन् घोरेऽथमुच्यति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहा विरासीः त्वं कालनेमिमत्
मम मथ त्वङ्कालनेमि मथमालिमुखाञ्च गन्धः शक्रो जघान बलिजं धवलान् सपाकान् शुष्काद्रदुष्करवधे नमुचौ चलूने भेनेन नारदगिराण्य रणन्त्वं योषावपुर्दनुजमोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशग भूतैः समङ्गिरिजया च कतः पदन्ते स्तुत्वा ब्रवीदभिमतं त्वमथोतिरोधाः आरामसीमणि च कन्दुकघातलाल् लीला लोलायमाननयनाङ्कमनीमनोज्ञां त्वामेष वीक्ष्य विकलत्वसनां मनोभूः वेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवती मुपधाव्य देवे देवग वीर्यप्रमोक्ष विकसत् परमार्थबोधग त्वन्मानितस्तव महत्त्वमुवाच दिव्यैः तत्तादृशस्त्वमववात निकेतनाथ इति श्रीमन्नारायणीये देवानामृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते। नारायणाखिलगुरु भगवन्नमस्ते। 30तमं दशकं वामनावतारवर्णनम्। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीम् चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितिर्विषण्णाः तङ्काश्यपन्निजपतिं शरणं प्रपन्नां त्वत्पूजनं तदुदितं हि पयोव्रताख्यं साद्वादशाहमचरत् त्वयि भक्तिपूर्णाम् तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्च तामिह भवत्तनयो भवेयं गोप्यम् अधीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं साद्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरगणे कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं तत्क्षणे त्वन्तक्षणे पटुतमौ वटुरूपभामाद्धाग तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्षिपं
वलयादिभिरर्च्यमानः देदीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिग्रहं प्रकृताश्वमेधं गात्रेण भावि महिमोचित गौरवं प्राग्व्या वृण्वतेव धरणिं चलयन्नयासीः छत्रं परोष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुं तान्नर्मदोत्तरतटे हयमेधशालाम् आसेतु चित्वैरुचा तव रुद्धनेत्रैः भास्वान् इमेष दहनोनु सनत्कुमारः योगीनुकोयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थं प्रह्लादवंश जतया क्रतुभिर्द्विजेषु विश्वासतोऽनुतदितन्दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्त्वौ विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते, नारायणाखिलगुरु भगवन्नमस्ते। त्रिंशत्तमं दशकं फलितर्पहरणवर्णनम्। प्रीत्या दैत्यस्तवदनुमखः प्रेक्षणात् सर्वथापि त्वामारात्य नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये। तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णप्यस्तोच्छेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते कस्य कास्यन्न वा स्यात् विश्वेशं मान्तृपदमिह कियाचसे बालिशस्त्वं सर्वा भूमिं वृणुकि ममुनेत्यालपत्वां सत् तृप्यन् यस्माद्दर्पात्रिपदपरिपूर्त्यः क्षमक्षेपवादां बन्धं चासावगमदतदर्पोऽपि गाधोत्पशान्त्यै पादत्रय्या यदि न मुदितो विष्टपर्णापि दुष्येदित्युक्तेऽस्मिन् वरद भवते दातु कामेत तोयं दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेव्यं
हरिरयमिति व्यक्तमेवाबभाषे याचत्ये वै यति स भगवान् पूर्ण कामोऽस्मि सोऽहं तास्यां एव स्थिरमिति वदन् काव्यक्षेप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया तत्तपाध्याय दुभ्यम् चित्रं चित्रं सकलमपि स प्रार्पयत्तोय पूर्वं निस्सन्देहन्दिति कुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाणे मुमुचुरुषयः सामरा पुष्पवर्षं दिव्यं रूपं तव च ददितं पुष्यता विश्वपाजामुच्चैरुच्चैर्बृहदवधीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रन्नि च पदगतं पुण्डरीकोद्भवोऽसौ कुण्डितोयैरसिचद पुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुनन्नृते खेचरैरुत्सवेऽस्मिन् भेरिन्निघ्नन् भुवनमचिरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनमतिमृते भर्तुरारब्ध युद्धा देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ विसति पुरतो यद्वशात् प्राग्जिता स्मः किवो युद्धैरिति बलिगिरा तेऽथ पातालमापुः पाशैर्बन्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्य कंपौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्सञ्च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैस्सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये फलितर्पहरणवर्णनं नाम एकदृंशत्तमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते, नारायणाखिलगुरु भगवन्नमस्ते। द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम्। पुरा हयग्रीवमहेसुरेण षष्ठान्तरान्तोद्यदकाण्डमकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्सखिल मत्स्यरूपं सत्यव्रतस्य त्रमिलाधिपरतु भरतुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वमदृश्य
कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यताः कश्चन बालमीनः सिप्तञ्जले त्वां चकितौ विलोक्य निन्ये भूपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलसीञ्च कूपौ वापीं सरश्चानशिषे विभो त्वं क्षिप्तञ्जले त्वां चकितौ विलोक्य निन्ये भूपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलसीञ्च कूपं वापीं सरश्चानुशिषे विभो त्वं प्रभावाद्भवदाज्ञदयैव नीतस्तब्धस्त्वं मुनिना वयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः साधमपारवारिं युद्घूर्णमानशरणय्ययौ त्वां धरान्त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयां झषाकृतयो जनलक्षदीर्घां तरतेजसन्त्वां निरीक्ष्य दुष्टा मुनयस्त्वदुक्त्या त्वद्दुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागां संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्न चारीः कल्पावधौ सप्तमुनीन् पुरावत् परस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यमनुमादधानः क्रोधात् धयग्रीवमभिधृतो भूः स्वस्तुङ्गशृङ्गक्षतवक्ष सन्तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृते तदानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरु भगवन् नमस्ते। नारायणाखिलगुरु भगवन् नमस्ते।